ओम श्री गणेशाय नमः। तदेव रम्यं रुचिरं नवं नवं तदेव जयन्मनसो महोत्सवं तदेव सुकार्णवशोषणं नृणां यदुत्तमलोकयशो मुगीयते। अहम् इदानीं श्रीमद्भागवत पुराणस्य नम्रनिवेदनं पठामि। इदानीं के नाम जीविनो जाग्रति जगति गतिमन्तो गतिकाश्च यान् कवलित जडजंगमः कालभुजंगमः कदापि नाभितो विभीषयति स्वीय विभीषिकया कयापि सदेह देह गेह स्नेहा अनुबंध निबंधन बंधन मुपेताः केनचिदप्युपायेन ततो मुक्तिमीप्सन्ति निरन्तरं निरन्तरायाम्। के वा मानवा अंतरंतराल प्रजाज्वल्य मानातीत दुरादिव्याधि शताधिक विपज्जाल ज्वलन ज्वाला माला निरवधि दंदह्य मानसा न साधु मानसायन रसायना वगाह नमहन्यन हन्यहनि कामयन्ति। परन्तु का पंथः निःश्रेय शपथ प्राप्ते को वा मंथा पारावार विहीनस्य संसारमहो दधीर्यो यं मृत्युपलब्धिर्निदानं भवेदिति निश्चेतु मशक्नुवन्तो जनाः प्रायेण सीदन्ति विषीदन्ति च सन्ततम्। न केवलमपेक्षावानेव अपेक्षावान् प्रेक्षावांश्च जनः प्रायसो भववारिनिधिये ऋतुङ्गतरङ्गैरितस्ततो रिञ्जमाण इवावलोक्यते। यामेव देहिनां दयनीयां दशां दर्शमकारण करुणा वरुणालयो दीनो दीनबन्धुर्भगवान् शेषलोकशोकाणवशोषणाय भूतले समवतीर्य निजां स्मरणाहं मधुरां शेषसौख्यशीलां क्लेशकीलां ललितलीलां निखिलजन्मनः कुमुद मोदिनीं कमनीयां सुयशः कौमुदीं च वितनोति यां रसनया स्वादमास्वादं श्रवणपुटः पायं जनाः कालव्यालविषज्वाला जलधेवलयम् गोस्पदमिवानाय समुल्लङ्घ्य तदीयां परमानन्दमयीं मदवीयसीमुपयन्ति। स एव नक्तन्दिव मनुरक्तजनवत्सलो भगवान् निजपुरातनज्ञानराशि प्रकाशाय वेदानां व्यासाय च वेदव्यासरूपतया नवतार्य सर्ग प्रतिसर्गादिलक्षणलक्षितानि
इतिहास पुराणानि स्वतः प्रमाणानि प्रकट्य वेदं समुपबृंहयति तेष्वेव च भवदीया दिव्यलीलानुचरितानि तानि तदुपदिष्टज्ञानामृतपरिप्लुतानि संकललोकसुलभानि सम्पादयत्यनुकम्पापुरःसरम् तादृशेष्वेव पुराणेष्वन्यतमं धन्यतमं महापुराणमूर्धन्यतमं चेदं भागवतं भाग्यवतां धनं प्रतिधनं च सौभाग्यभाग्यस्य विभातितरां नितरां भूतले एतद्देव कालव्यालत्रासप्राणशकरं यथोक्तं पाद्मे कालव्यालमुखग्रासत्रास निर्णासहेतवे श्रीमद्भागवतं शास्त्रं खलो कीरेण भाषितम् इति एतद्देवा द्वितीयमनुपमं च मुक्तिसाधनं प्रतिपदं प्रतिपादितम् एकं भागवतं शास्त्रं मुक्तिदानेन गर्जतीति इदमेव वासुदेव तेजसोपबृंहितं तदीयनिवासपदं भगवतो वाङ्मया वतारस्य सुगीयं यद् भवेत्तेजस्तच्च भागवते दधात् तिरोधाय प्रविष्टो यं श्रीमद्भागवतार्णवम् तेनेयं वाङ्मयी मूर्तिप्रत्यक्षा वर्तते हरिः इति पाद्मवचनात् श्रीमद्भागवतग्रन्थोऽयं वसुधा सुधा राशिर्यो ह्यात्रा बुधानामपि सुलभः परत्र च विबुधानामपि दुर्लभः युक्तमुक्तं चेतत् श्रीमद्भागवते वार्तासुराणामपि दुर्लभेति किं बहुना पुराणपरिवृद्धोऽयं कामनामाक्रमितुं वामनावतारः क्रोधः गहन दहनाय दावदहनः लाभलोभ लुण्ठाकः पाटनपटिः तद् पाटचरः स मुदिरभञ्जनः परभञ्जनः मात्सर्य तृणभारुसारणचर्या परिचर्या चरणचक्रवादः संशया शयनस्थली चिकित्सालयः दम्भजम्भू भेदनाय दम्भूलिः कलुषाद्रिकुलिशः भेदभ्रान्तिर्भिदुरः निखिलज्ञान निशातनाय प्रभात भानुर्विज्ञानमयः रागद्वेषाद्यखिलदोषमोषकरः कश्चित् पश्चिमपुण्यप्रभावातिशयश्च अत्रा मन्दानन्दमप्रेम भक्ति मन्दाकिनी मन्यते अत्र कलिं दहन्ति सत्कर्म कलिं दजापि वन्द्यते अत्रैव च सर्वस्ववाह संज्ञान सरस्वती नितरां नन्द्यते पुराणेऽस्मिन् संस्कृते सिन्धुतारणतरणीरिवा नैकविधसाधनसरणैः संलक्ष्यते यत्र तत्र बहुधा वर्ततयो वितता वीक्षन्ते यदाश्रयमाश्रयतां सतां मनोरथा फलन्ति च सततं निजाश्रितः जनानल्प मनोरथो कल्पतरुरिवेदं पुराणमाकल्पमुज्जृम्भते अतः सर्वथैं तदेवाश्रयणीयं सुधीभिः
पारे वाचामस्ति महत्त्वं भगवतो भागवतस्य च निशः शेषो पशेषतया वक्तुं किमुतास्मादृशो मां सदृशः तथाप्यथा वाच्यः सर्वं स्वमतिपरिणामावधि गृह्णन्नीति ज्ञानेन यत् कदाचित् क्वचित् केनचित् किञ्चिदुच्यते तदप्यखिलद्वीपदीपाय भगवते भास्वते दीपप्रदर्शनमिव विडम्बनमात्रं स्वकीय श्रद्धा भक्त्यभिव्यञ्जनमात्रमेवेति वा मनसि कृत्य तदौचित्यं सर्वसमर्थनीयं सत्यं तु पुनरीयदेव न वयं शक्ता भगवतो भागवतश्च भागवतानां च माहात्म्यप्रकाशने तस्तूष्णीमेवास्महे इदं पुनरनुभूतचरं दिष्टचरं च बहूनां महात्मनां यच्छ्रीमद्भागवतस्य श्रेयग्रहणेन परिहृत चाञ्चल्यायाः सम्पाया इव भगवतनुकम्पायाः प्रकाशः शनैः शनैरुत्तरोत्तरमुत्कर्षेणान्तव्योम्नि वितायते कियद्वचां कियद्वा संकलायां श्रीमद्भागवतं स्वधीयानेः कतिभिर्हापिता विद्यामयी भ्रान्तिः कति वा नावापिता शाश्वतीं शान्तिं यतो भागवतो वाङ्मयावतारा श्रीमद्भागवतम् इदं भागवतं नाम पुराणं ब्रह्म संहितम् इदं भागवतं नाम पुराणं ब्रह्म संहितम् इति वचनात् ब्रह्मपदेन तु इह परं ब्रह्म बोधव्यं न वेदः भागवतस्य निगमकल्परूफलत्वेनोपकर्मणात् यः स्वानुभूतमखिलश्रुतिसारम् इत्यादीना श्रुतिसारत्वप्रतिज्ञानाच्च निगमस्य कल्पतरो फलं श्रुतिसारश्च भगवान् श्रीकृष्ण एव तदा भिन्नतया भागवतमपि तदा व्यपदिश्यते फलत्वरूपेण नात्र माधुर्यातिशयः सूच्यते माधुर्यं फल एवास्वाद्यते न पादपे फला माधुर्यमपेक्षैव पादानां प्रशस्तताख्याप्यते अतो निगमादप्यतिशय सौभाग्यशाली धुरिणां श्रीमद्भागवतं नाम महापुराणमिति नात्र संशयलेशोऽपि श्रीमद्भागवतीय विषयाणां सप्रपञ्चमुपपादनस्य संक्षिप्तेऽस्मिन् निवेदने नास्त्यवसरो वकाशस्य पुराणस्यास्य ज्ञाने भक्ता उभयत् यत्र वा चरमं तात्पर्यं ज्ञानस्य भक्तेश्च कीदृशं स्वरूपमित्यादिर्विवेचनमावश्यकमपि स्थानसङ्कोचाद् परिहीयते तथाप्यनुबन्धचतुष्टय ज्ञानं विना कस्मिंश्चिदपि ग्रन्थे कस्याचिदपि प्रवृत्तिर्दुष्कृतया तदिदानीं प्रदर्शयते धर्मा प्रोजित कैतवोऽत्र परमो निर्मत्सराणां सतां वेदं वास्तवमत्र वस्तुशिवदं तापत्रयोन्मूलनम् इत्यस्मिन् श्लोके विशेषतोऽनुबन्धबन्धनमेव विलोक्यते तथा हि अत्र भागवते प्रोजित कैतवः परमो धर्मो निरूप्यते कैतवं फलाभिसन्धिस्तद्रहितो निष्काम इति यावत् अत एवायं निर्मत्सराणां सतां धर्मः मात्सर्यं हि
कलुषितचित्तेष्वेव विलोक्यते निष्कामा एव निर्मत्सरा भवन्त्यतस्तेषां धर्मस्य कामकैतवरहितत्वं युज्यत एव। अत एवायं धर्मो भागवत धर्मतया व्यपदिश्यते भागवतानामेव निर्मत्सरत्वात् भागवत धर्मनिरूपणायैव भागवतावतारस्योपकर्मणाच्च तथा च संगच्छति। किं वा भागवता धर्मानाप्रायेण निरूपिता प्रिया परमहंसानां तयैव ह्यच्युतप्रियः इति व्यासवचनं। किञ्चित् वास्तवं वेद्यं शिवदं वास्त्वपीह प्रकाश्यते। वास्तवमिति सत् वेद्यमिति चित् शिवदमिति चानन्दं लक्ष्यते। सच्चिदानन्दोपलक्ष्यते ब्रह्म चेहोपदिश्यत इति भावः। उक्तं चोपसंहारेऽपि अत्रानुवर्ण्यते भीक्षणं विश्वात्मा भगवान् हरिः इति श्रावितो यच्च मे साक्षादनादिनिधनो हरिः इति च एतेन विषयो निरूपितः। सम्बन्धस्तत्र बोधव्यभावो बोधव्यः। ततश्च जिज्ञासवो मोक्षवो विरक्तः भवभयभीता चाधिकारिणः इति सिद्ध्यति। तापत्रयोन्मूलनमिति प्रयोजनं लक्ष्यते। न हि दुःखत्रयाभाव एव मोक्ष सांख्यावदिहाभिमतः शिवदमिति विशेषेण तापत्रयोन्मूलनमिति प्रयोजनं लक्ष्यते। न हि दुःखत्रयाभावाय रूप एव मोक्षं सांख्यावदिहाभिमतः शिवदमिति विशेषेण शिवत्वानुभूतेश्च विपरीतत्वेन मोक्षस्य भावरूपताव्याघातात्। अतो बोधो मुक्तिर्भगवत प्राप्तिर्वा प्रयोजनमस्येत्येवं रूपेणानुबन्धचतुष्टयं स्वीकरणीयम्। ननु अत्र सर्गो विसर्गश्च इत्यादीना सर्गादिवर्णस्याप्युपक्रान्तत्वेन कथं पूर्वोक्त एव विषयो वधार्यत इति चेच्छूयताम्। पुराणलक्षणसंगमनाय सर्गादीनामानुषङ्गिकं वर्णनमिह बोधव्यं। न हि तत्र विपक्षः स्थूलभूतानां भूगोलखगोलयोर्विराड ब्रह्माण्डस्य च वर्णनं भगवतः स्थूलरूपनिरूपणाभिप्रायेण बोधव्यं। न तु भौगोलिकज्ञानसम्पादनाय परिवर्तनशीलेऽस्मिन् जगति क्वचित् कालविशेषे लिखितस्य भूगोलवर्णनस्य सदैवोपयोगसम्भवात्। अतो न तत्रेदानीन्तन दृष्टभूगोलवर्णनेन सह संगतिरन्वेष्टव्या। आधुनिकैः स्थूलदृष्ट्या समक्षं दृश्यमानस्य स्थूलजगतो वर्णनं क्रियते। महर्षिभिस्तु योगशक्त्या मनसा प्रत्यक्षीक्रियमाणानां सूक्ष्मलोकानां च चित्रणं विहितमित्युभयत्र साम्याभावः सुस्पष्ट एव। तस्मात् भगवतः स्थूलरूपानुध्यानार्थमेव विराड ब्रह्माण्ड वर्णनमिति नात्र विसंवादः। तथा च सुखेनाप्युक्तं स्थूले भगवतो रूपे मनः संधारयेद् धिया इति न चैतावता पुराणनाम प्रामाण्यं संख्यं पयसामरणव इव वचसां परमात्मन्येव प्रियवसानामिति कृत्वा परात्मपरतया
पौराणिकवर्णनस्य सर्वथा प्रमाणभूतत्वोपगमात्। किंच चतुर्दशसु विद्यासु पुराणमप्येका विद्या। पुराणलक्षणं च सर्ग प्रतिसर्ग वंश मनमंतर वंशानुचरित रूपम। यद्यपि सर्गसंहारयोर्मूलं श्रुत्वा वैवाम्नातमं तथापि तदीयं सुस्पष्टं सविस्तरं च वर्णनं पुराणादृते नान्यत्रोपलभ्यते। वंशमन्वन्तरादीनां तु वर्णनं पुराणेष्वेव दृश्यते नान्यत्र। वामदेवा वसिष्ठादि ब्रह्मर्षीणां मन्वन्तरादि राजर्षीणां श्रीरामकृष्णाद्यवताराणां चेति वृत्तं श्रवणायापि नोपलभ्यते। पुराणं चेन्न स्यान्महाभारतसहितं न हि पुराणानां कश्चित् कालोर्वद्धर्तुं शक्या अनादित्वात्। न च पुराणेषु राजवंशवर्णना तदनुभावित्वेन तेषामनादित्वं न स्यादिति शङ्क्यं। तेन प्रतिकल्प भाविराजवंशवर्णन स्वीकारात्। ननो प्रतिकल्पं तुल्यः सर्गो न स्यादिति चेन्नाधाता यथा पूर्वमकल्पयत् इति श्रुत्वा प्रतिकल्पं समानसृष्टे समर्थितत्वात्। न च तथा स्वीकारेऽपि नैवानादित्वं संशेष्यति। यथा संसारचक्रमनादि तथैव राजादिवृत्तमपीति स्वीकारे क्षत्यभावात्। अन्यथा वेदानामप्यनादित्वं न स्यात्। ऊर्वशी हाप्सरः सा पुरुरवसमेनं चक्रमे। राजादि वृत्तमपीति स्वीकारे क्षत्यभावात्। अन्यथा वेदानामप्यनादित्वं न स्यात्। ऊर्वशी हाप्सरः सा पुरुरवसमेनं चक्रमे इत्यादि श्रुतिभिरितिवृत्तस्योपवर्णितत्वात्। तस्मा दक्षतमनादित्वं पुराणानाम् अत एव छान्दोग्येऽपि पुराणं श्रूयते। इतिहासपुराणं पञ्चम वेदानां वेदमिति मात्स्यं कर्ममित्यादि समाख्यास्तु प्रवचननिबन्धना न तु तन्निर्माणनिबन्धनः। आनपूर्वी निर्माणनिबन्धना वा काठकादिवत्। तस्मात् सिद्धमेतत् पुराणविद्या सनातनी। अत एव कल्पादो ब्रह्मपुराणं मनसास्मरत् इत्युच्यते। यथा हि वेदानां त्रिकाणविषयत्वेऽपि ब्रह्मात्मविषयत्वमेव प्रियवस्यति तथैवान्येषां पुराणानां भागवतस्य चेति न कोऽपि विसंवादः। ज्ञाने भक्तो निष्कामधर्मे च समादर एव श्रीमद्भागवतस्य। यत्र कर्मिणामुपरि क्वचित् कटाक्षो वलोक्यते तत्र कर्मपदेन हिंसाद्यधर्म प्रधानं सकामकर्म बोधव्यं। प्रोजितः कैतव धर्मनिरूपण प्रस्तावे नाविरोध्यस्येत्सत्वात्। एतेन कर्म प्रत्याख्यानपरं भागवतं शास्त्रमिति वदन्तः परास्ताः। नाचरेद्यस्तु वेदोक्तं स्वयमज्यो जितेन्द्रियः। विकर्मणा ह्यधर्मेण मृत्योर्मुपैति स इति वचनेन विहित कर्मावहेलन
रतानां दुर्गतिप्रतिपादनात् यच्च पुराणेषु भागवते च कथा वस्तूनि सैन्यादि सामग्री वर्णनेन जनसंख्या वर्णनेन च संभाव्यमिव किंचित् निबध्यते तदपि बहुत्वतात्पर्येणेति ज्ञातव्यम्। यद्यपि न क्वचित् सुप्तिङ्गपदप्रयोगेषु लौकिकव्याकरणनियमानां व्यतिक्रमो दृश्यते तदपिच्छान्दसत्वात् समाधेयम्। इतिहासपुराणं पञ्चमम् इति श्रुत्या निगमतरफलत्वरूपेण न च भागवतं वेदतया व्यपदेष्टुं शक्यम्। अतएव तत्र यानि पदानि यथा प्रयुक्तानि तानि तथैव शुद्धानीति मन्तव्यं। छन्दसि दृष्टानुविधानात् व्यासस्य पाणिन्यादि नियम पारवस्याभावाच्च व्यासेनापि पूर्वसिद्धान्येव पुराणानि संकलितानीति च नीति न विस्मर्तव्यम्। अत एव तत्र आश्रित्वात् समाहितं श्रीधरादिभिरिति सर्वं समञ्जसम्। वंशमन्वन्तरादीनां वर्णनमपि जगतो नश्वरत्वदर्शनद्वारा ततो वैराग्यमुत्पाद्य परमात्मनि रागोद्वर्धनायैवेति पूर्ववत् संगमनीयम्। अन्यथा मुक्तिरूपप्रयोजनसाधने तेषामुपयोगाभावेन वर्णानां संगत्यापत्तिः तदा चोच्यते। भागवते पर्यवसानेऽपि कथा इमास्ते कथिता महीयसां विताय लोकेषु यश पर्येषुषां विज्ञानवैराग्य विवक्षया विभुः इति यस्तुत्तमश्लोकगुणानुवादः संगीयते भीक्ष्ण ममङ्गलग्नः तमेव नित्यं शृणुयादभीक्षणं कृष्णे मलां भक्तिमभीप्समानः इति च। एवं च सर्वाश्रयभूते परमात्मन्येवैकस्मिन् तात्पर्यं भागवतस्येति निश्चप्रचं वक्तुं शक्यते। उक्तं च दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणं वर्णयन्ते महात्मानः श्रुतेनार्थेन चाञ्जसा इति। आश्रया एव दशमं लक्षणम्। आश्रय पदार्थश्च आभासश्च निरोधश्च यतश्चाध्यवशीयते स आश्रय परं ब्रह्म परमात्मेति शब्द्यते इति वचनात् परमात्मरूप एवेत्यल्लं पल्लवितेन विद्यावतां भागवते परीक्षेति प्रसिद्धेवं भागवतस्य विषयगाम्भीर्यमनुमीयते। उपलभ्यन्ते चास्योपरि नानाभाषासु निबद्धा बहुविधा व्याख्याः। देवभाषायां तु भागवतोपरि बहुषष्टिकाष्ठिकीताः सन्ति। एतेन श्रीमद्भागवतस्य लोके समादरणीयता समुसूच्यते। महता च सत्यमेवेतद् यद् भागवतधर्माणां चेद् विश्वस्मिन्नस्मिन् सर्वतः प्रचारो भवेत्तर्हि न दन्दहित दुःखदावदहनज्वालाय मिदानीमेव कोऽपि जागतिको जना अहो जगति यथा यावानपि प्रसारः सम्भवे। श्रीमद्भागवतस्य
तदर्थ मुद्योगो विधातव्या एवास्माभिर्निः सपथपान्थैः निजैर्निरतिशयैर्गुणगणैर्धन्यं पुराणमूर्धन्यमिदं भागवतं स्वीयेन महता महत्त्वेन परं परिख्यातं परितः प्रसृतं सर्वदा समादृतं च समस्तपुराणान्तरोत्तरापेक्षया तथाप्यधिकतरः काङ्क्षितोऽस्त्येति तदर्थं यतनीयमेव सर्वैः